এখন ভিন্ন সুরে আবৃত্তি করা হচ্ছে মহামঙ্গল সূত্র। बहुदेव मनुष्याच मङ्गलानि अचिन्तयन् आकङ्कमानसुत्थानं ब्रूहि मङ्गलमुत्तमं ब्रूहि मङ्गलमुत्तमम् असेवनाच बालानां पण्डितानां च सेवना पूजा च पूजनीयानां एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् पतिरुपदेशवासो च कुप्पे जगत् पुण्यता अत्थसम्मपनिधि च एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् बहुसत्यं च सिद्धं च विनयो च सुशिक्षितो सुभाषिता च या वाचा एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् मातृपितु उपट्ठाना पुत्रधारास्तसङ्गहो अनाकुला च कम्मन्ता एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् दानं च धम्मचर्या च यातकानां च सङ्गहो अनवच्यानि कर्माणि एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् आरति विरति पापा मज्जपाना च संयमो अपमादो च धम्मेषु एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् गार्भो च निवातो च सन्तुष्टि च कथयुता कालीन धम्मसवनम् एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् खन्ति च सुवचसता समनानां च दर्शनं कालेन धम्मसाकच्छा एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् तपो च ब्रह्मचर्यं च आर्यसज्जनदर्शनं निम्बानसज्जक्रिया च एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् पुट्टस्य लोकधम्मेः चित्तं यस्य न कम्पति अशोकं विरजं क्षेमम् एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् एतादृशानि कृत्वा सम्बद्धमपराजित सबद्धसोऽति गच्छन्ति तेषां मङ्गलमुत्तमन्ति तेषां मङ्गलमुत्तमन्ति।